ओंकारोबिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणम् अथ एकादश अध्याय अष्टमस्कन्धः देवासुर संग्राम समाप्ति। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं गुरुः रसिका भुवि भावुकाः। श्रीशुक उवाच अथोऽसुरः प्रत्युपलब्धचेतसः परस्य पुंसः परयानुकम्पया जग्नुर्भृशं शक्रसमीरुणादय तान् तान् रणे जैरभिसङ्गता पुरा। वैरोचनाय संरब्धो भगवान् पाकशासनः उदयच्छब्ददा वज्रं प्रजाहायेति चुक्रसुः। वज्रपाणिस्तमाहेदं तिरस्कृत्य पुरस्थितं मनस्विनं सुसम्पन्नं विचरन्तं महामृदे। नटवन्मूढमायादीर्मायेशान्नुजिगीषसि जित्वा बालान् निबद्धाख्यान् नटो हरति तद्धनम्। आरुरुक्षन्ति मायावीर्पुष्यस्तुष्णन्ति जे दिवं तान् पश्यन् विधूनम्य ज्ञानपूर्वस्माच्च पदा दधा। सोऽहं दुर्मायिनस्ते दद्य भद्रेण शतपर्वणा शिरो हरिष्ये बन्धात्मन् घटस्व ज्ञातिभिः सह। बलिरुवाच संग्रामे वर्तमानानां कालचोदितकर्मणां कीर्तिजयो जयो मृत्युः सर्वेषां शिरनुक्रमात्। ततिदं कालरसनं जनाः पश्यन्ति सुरयः न हृष्यन्ति न शोचन्ति तत्र जुह्यं पंडिताः। न भयं मन्यमानानाम् आत्मानं तत्र साधनं गिरो वः साधुसत्यानां गृह्णीमे मर्मताडनः। श्रीशुक उवाच इत्याक्षिप्य विभुं वीरो नाराचैर्वीरमर्दनः आकर्णपूर्णैरहन् दाक्ये पैराहतं पुनः।
एवं निराकृतो देवो वैरिणा तच्चवादिना नामृष्यत् तदधिक्षेपं तत्राहत इव द्विपः प्राहरत् कुलिशं तस्मा अमोघं परमर्दनः शयानो न्यपतद्भूमौ छिन्नपक्ष इवाचलः सखायं पतितं दृष्ट्वा जम्भो बलिसखः सुहृत् अभ्रयात् सौहृदं सख्युर्हतस्यापि समाचरन् स सिंहबाहवासाद्य गदामुद्यम्य रङ्घसा जत्रावताडयच्चक्रं गजं च सुमहाबलः गदाप्रहारव्यथितो भृशं विहोलितो गजः जानुभ्यां धरणिं सृष्ट्वा अस्मलं परमं जजो ततो रथमातलेन हरिभिर्दशशतैर्वृतः आनीतो द्वीपमृत्सृज्य रथम् आरुरुहे विभुः तस्य तत्पूजयन् कर्म जन्तुर्दानवसप्तमः शूलेन ज्वलतां तं तु स्वयमानो हनन् वृधे सेहे रुजं सुदुर्मर्षां सत्त्वम् आलम्ब्य मातळे इन्द्रो जम्भस्य संक्रुद्धो वज्रेणापहारत्शिरः जम्भं श्रुत्वा हतं तस्य ज्ञातयो नारदादृशे नमुचिश्च बुलः पाक तत्रापेतुस्तरान्विता वचोभिः परुषैरिन्द्रम् अन्तर्दयोश्चमर्मसु सररैर्वाकिरन्मेघा धाराभिरिव पर्वतम् हरिन्दश शतान्यायो हर्जस्य शौषस्य बुलस्तरैः तावद्भिर्दर्शयामास जुगपल्लवहस्तवान् शताभ्यां मातलिं पाको रथं सावयवं पृथक् सकृत्सन्धानमुख्येन तदद्भुतमहुद्रणे नमोति पञ्चदशभिः स्वर्णपुङ्खैर्महेशुभिः आहत्य व्यनदत्सङ्ख्ये शतयो युवतो यदः सर्वतः शरकूटेन शक्रं सरससारथिं छादयामासुरसुराः प्रावृत सूर्यं विभाम्बुधाः अलक्ष्यन्तस्तमतीव विहुलाः विचुक्रसूर्यैव गणाः सानुगाः अनायकाः शत्रुबलेन निर्जिता वणिक्पथा भिन्ननभो दथर्णवे ततस्तूराषाढी सुबद्धपञ्जरात् विनिर्गत शाश्वरथध्वजाग्रणिः बभौ दिशः खं पृथिवीं च रोचयन् स्वतेजसा सूर्य विभक्षपादयत्यये निरीक्ष्य पृतनां देवः परैरभ्यर्जितां रणे उदयच्छत् रिपुं हन्तुं वज्रं वज्रधरोरुषा स तेनैवास्पदारेण शिरसि बलपाकयोः ज्ञातिनां पश्यतां राजन् जङ्घारो जनयन् भयन् नमुतिस्तत्पथं दृष्ट्वा शोकामर्षरुषान्वितः जिघां सुरेन्द्रं नृपते चकार परमोद्यमम् अस्मसारमयं शूलं घण्टाबद्धैमभूषणं प्रग्राह्याव्यत् अव्रत्क्रुद्धो हतोऽसीति वितर्जन् राहिणो देवराजाय निनदन् मृगराडिव तदापतद्गगनतले महाजवं विचिच्छिदे हरिर्यशुभिः सहस्रधा तमाहन्नन् नृपकुलिसेन कन्धरे दशान्वितो तत्सी दशपति शिरोहरन् न तस्य हि तुषमपि वज्रभुर्जितो विभेदचक्षुरपतिर्नोदशेरितः तदद्भुतं परमिति वीर्यवृत्रभित् तिरस्कृतो नमुति शिरोदरत्वचा तस्मात्इन्द्रो विभेच्छत्रो वज्रप्रतिहतो जतः किमिदं दैवयोगेन भूतं लोकविमोहनं येन मे पूर्व इन्द्रियाणां पक्षच्छेदः प्रजात्यै ऋतो निविशितां भारैः पतत्रैः पततां भुवे तपः सारमयं त्वाष्ट्रं वृत्रोजेन विपाटित अन्ये चापि बलोपेता सर्वास्त्रैरक्षतत्वचः सोऽयं प्रतिहतो वज्रो मया मुक्तो सुरनृपे नाहं तदा तदे दण्डं ब्रह्मतेजोऽप्यकारणम् इति शक्रं विशदन्तं आह भावशरीशिरशरीरिणि नायं शुष्कैरथो नार्द्रैर्वधमरति दानवः मयास्मै यद्वरो दत्तो मृत्युर्नैरार्द्रशुष्कयोः
अतुल्यन्तस्तनिन्ये उपायो भगवन् रिपो तां दैवीं गिरिमाकर्ण्य भगवान् सुसमाहित ध्यायन् येन मथापस्तुत् उपायं उभयात्मकम् न शुष्केन न चार्त्रेण जहार न मुचेर तं तुष्टुर्मुनिर्गुणा माल्यश्च वाकिरन् विभुम् गन्धर्वमुख्यो जगतुर्विश्वावसुपरावसु देवदुन्दुभयो नेदुर्नर्तक्यो नन्दुर्मुदा अन्येऽप्येवं प्रतिद्वन्द्वान् वायुग्नि वरुणादयः सुदयामासुरस्त्रौघ्यं मृगान् केसरिणो दता ब्रह्मणा प्रेषितो देवान् देवर्षि नारदो नृप वारयामास विबुधान् दृष्ट्वा दानवसङ्ख्ययम् नारदोवाच भवद्भिरमृतं प्राप्तं नारायणभुजा श्रिया समेधितः सर्व उपारमकृतिग्रहात् श्रीशुक उवाच संयम्य मन्यो संरम्भं मानयन्तो मुनिर्वच उपगीयमानानुचरैर्जजुः सर्वे त्रिविष्टपम् जे अवशिष्टा रणे तस्मिन् नारदानुमतेन ते बलिं विपन्नमादाय हस्तं गिरिम् उपागमन् तत्र विनष्टभयवान् विद्यमान शिरोधरान् कुशना जीवयामास सञ्जीविन्या स्वविद्यया बलिष्ठो सनसास्पृष्टः प्रत्यापन्नेन्द्रियस्मृतिः पराजितोऽपि नाखिद्य लोकतत्त्वविचक्षणः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे देवासुरसङ्ग्रामे 11 अध्यायः भीमस्यापि रणे भङ्गो पुनेऽपि मतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोषः न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।